ඔබට කෝටිපති වරම් ලැබීමට වාසනාව ඇතත් ඒ සියල්ල වලකාලන දෝෂ ඔබේ ජන්ම කේන්ද්‍රයේ ඇති බව ඔබ දන්නවාද එම දෝෂ සියල්ල දුරු කිරීමට සමත් ඉන්දියාවෙන් ගෙන්වන ලද මේ බල සම්පන්න යන්ත්‍රය ඔබට ලබා ගැනීමට දැන් නෑමතුමක් ලබා දෙන්න 0.74 0.22 0.600 තුගිතා සීමිත බැවින් දැන් මැනවුම් කරන්න හරි हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनादप्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषता कांसोस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपत्ये लक्ष्मीर्मे नस्यतां त्वां वृणे आदित्यवर्णे तपसोधि जातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तु मायांतरायाश्च बाह्या अलक्ष्मी उपैतु मां देवसखः कीर्तिश्च मणिना सह हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषता कांसोस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां
आत्मिनी मीं शरणमहं प्रपत्ये लक्ष्मीर्मे नस्यतां त्वां वृणे आदित्यवर्णे तपसोधि जातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तु मायांतरायाश्च बाह्या लक्ष्मी उपैतु मां देव सखः कीर्तिश्च मणिना सह हरि ओम। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषता कांसोऽस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनी मीं शरणमहं प्रपत्ये लक्ष्मीर्मे नस्यतां त्वां वृणे आदित्यवर्णे तपसोधि जातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तु मायांतरायाश्च बाह्या लक्ष्मी उपैतु मां देव सखः कीर्तिश्च मणिना सह हरि ओम। हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहम् अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं
पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपत्ये लक्ष्मीर्मे नस्यतां त्वां वृणे आदित्यवर्णे तपसोधि जातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तु मायांतरायाश्च बाह्या लक्ष्मी उपैतु मां देव सखः कीर्तिश्च मणिना सह हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषता कांसोऽस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपत्ये लक्ष्मीर्मे नस्यतां त्वां वृणे आदित्यवर्णे तपसोधि जातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तु मायांतरायाश्च बाह्या लक्ष्मी उपैतु मां देव सखः कीर्तिश्च मणिना सह हरि ओम हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनी
श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नस्यतां त्वां वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपैतु मां देवसखः कीर्तिश्च मणिना सह हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषतां कांसोऽस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियं चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपद्ये लक्ष्मीर्मे नस्यतां त्वां वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तु मायान्तरायाश्च बाह्या अलक्ष्मी उपैतु मां देवसखः कीर्तिश्च मणिना सह हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह आवह जातवेदो
लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनी श्रियं देवी मुपह्वये श्रीर्मा देवी जुषता कांसोस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपत्ये लक्ष्मीर्मे नस्यतां त्वां वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तु मायांतरायाश्च बाह्या अलक्ष्मी उपैतु मां देवसखः कीर्तिश्च मणिना सह हरिः ॐ हिरण्यवर्णां हरिणीं सुवर्णरजतस्रजां चन्द्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवह ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनी श्रियं देवी मुपह्वये श्रीर्मा देवी जुषता कांसोस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चन्द्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारां तां पद्मिनीमीं शरणमहं प्रपत्ये लक्ष्मीर्मे नस्यतां त्वां वृणे आदित्यवर्णे तपसोधिजातो वनस्पतिस्तव वृक्षोध बिल्वः तस्य फलानि तपसानुदन्तु मायांतरायाश्च बाह्या अलक्ष्मी उपैतु मां देवसखः कीर्तिश्च मणिना सह हरिः ॐ
वर्णां हरिणीं सुवर्णरजतस्रजां चंद्रां हिरण्मयीं लक्ष्मीं जातवेदोम आवहा ताम आवह जातवेदो लक्ष्मी मनपगामिनी यस्यां हिरण्यं विन्देयं गामस्वं पुरुषानहं अश्वपूर्वां रथमध्यां हस्तिनाद प्रबोधिनी श्रियं देवीमुपह्वये श्रीर्मा देवीर्जुषता कांसोस्मितां हिरण्यप्राकारां आर्तां ज्वलन्तीं तृप्तां तर्पयन्तीं पद्मे स्थितां पद्मवर्णां तामिहोपह्वये श्रियम् चंद्रां प्रभासां यशसा ज्वलन्तीं श्रियं लोके देवजुष्टामुदारा